ஸ்ரீ குருபியோ நமக ஜெய் சீதாராம் அனைவருக்கும் நமஸ்காரம் ஸ்ரீ தினமான ஸ்ரீராம நவம் என்று வால்மீகி ராமாயணம் பால காண்டத்திலிருந்து ஸ்ரீராமர் ஜனனம் பாராயணம் செய்வது வழக்கம் இது அனைவரது வாழ்விலும் சுபிக்ஷத்தையும் மங்களத்தையும் தரும் மேலும் நமது மனத்தினுள்ளும் தர்மமும் சத்தியமும் வடிவமே ஆன ஸ்ரீராமர் பிறந்து அகங்காரம் காமம் குரோதம் போன்ற ராவணாதி ராட்சசர்களை வதம் செய்து நம் வாழ்வும் ராமமயமாக இனிமையானதாக ஆக ஸ்ரீ சீதாலக்ஷ்மண பரத சத்ருக்ன ஹனுமத் சமேத்த ஸ்ரீராமச்சந்திரமூர்த்தியை வேண்டுவோம் ஸ்ரீ குரு நமஹ शुक्लाम्बरदरम् विष्णुम् शशिवर्णम् चतुर्भुजम् प्रसन्नवदनम् ध्यायेत् सर्वविघ्नोपशान्तये वागीशाद्यासु मनसः सर्वाणामुपक्रमे यम् नत्वा कृतकृत्याः स्युस्तम् नमामि गजाननम् गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुः साक्षात् परब्रह्म तस्मै श्रीगुरवे नमः अखण्डमण्डलाकारम् व्याप्तम् येन चराचरम् तत्पदम् दर्शितम् येन तस्मै श्रीगुरवे नमः दोर्भिर्युक्ता चतुर्भिस्फटिकमणिमयीमक्षमालां ददाना हस्तेनैकेन पद्मं सितमपि च शुकं पुस्तकं चापरेण वासाकुन्देन्दुशङ्कस्फटिकमणिनिबाबा समाना समाना सा मे निवसतु सर्वदा सुप्रसन्ना कूजन्तं राम रामेति मधुरं मधुराक्षरम् आरुह्य कविताशाकां वन्दे वाल्मीकिकोकिलं यः पिबन् सततम् रामचरितामृतसागरम् अतृप्तस्तं मुनिम् वन्दे प्राचीतसमकल्मषम् गोष्पदीकृतवाराशिं मशकीकृतराक्षसं रामायणमहामालारत्नं वन्दे अनिलात्मजम् अञ्जनानन्दनं वीरं जानकीशोकनाशनम् कपीशमक्षहन्तारम् वन्दे लङ्काभयङ्करम् उल्लङ्घ्य सिन्धो सलिलं सलीलं, सलीलं यशोकवन्हिम् जनकात्मजायाः आदाय तेनैव ददाह लङ्काम् नमामि तम् प्राञ्जलिराञ्जनेयम् आञ्जनेयमतिपाटलाननम् काञ्चनाद्रिकमणीय पारिजाततरुमूलवासिनम् भावयामि पवमाननन्दनम् यत्र यत्र रघुनाथकीर्तनम् तत्र तत्र कृमस्तकाञ्जलिम् बाष्पवारि परिपूर्णलोचनम् मारुतिम् नमत राक्षसान्तकम् मनोजवम् मारुततुल्यवेगम् जितेन्द्रियम् बुद्धिमताम् वरिष्ठम् वातात्मजं वानरयूतमुख्यम् श्रीरामदूतम् शिरसा नमामि देही सकितं सुरद्रुमतले हैमे महामण्डपे मध्ये पुष्पकमासने मणिमये वीरासने सुस्थितम् अग्रे वाचयति प्रभञ्जनसुते तत्त्वम् मुनिभ्यः परम् व्याख्यान्तम् भरतादिभिः परिवृतम् रामम् भजे श्यामलम् वामे भूमिसुता पुरश्च हनुमान् पश्चात् सुमित्रा सुतः शत्रुघ्नो भरतश्च पार्श्वदलयो वारिवादिकोणेषु च सुग्रीवश्च विभीषणश्च युवराड् तारा जाम्बवान् मध्ये नीलसरोजकोमलरुचिम् कोमलरुचिम् रामम् भजे श्यामलम् रामं मानुजम् सीतां भरतम् भरतानुजं सुग्रीवं वायुसूनाश प्रणमामि पुनः पुनः नमोऽस्तु रामाय सलक्ष्मणाय देव्यै च तस्यै जनकात्मजायै नमोऽस्तु रुद्रेन्द्रयमाणिलेभ्यो नमोऽस्तु चन्द्रार्कमरुद्गणेभ्यः चरितं रघुनाथस्य शतकोटिप्रविस्तरम् एकैकमक्षरं एक पुंसां महापातकनाशनं वाल्मीकिगिरिसम्भूता रामाबोनिधिसङ्गत श्रीमद् रामायणे गङ्गा गुणादिभुवनत्रयं वाल्मीकिर्मुनिसिंहस्य कवितावनचारिणः शृण्वन् रामकथानादं कोणयाति पराङ्गतिं जानकीकान्तस्मरणं जय जय राम की जै जै राम आञ्जनेयस्वामिकी जय सद्गुरुनाथमहाराजकी जय ॐ अथ श्रीमद्वाल्मीकि रामायणे बालकाण्डे अष्टादश सर्गः निर्वृत्ते तु कृतौ तस्मिन् हयमेदे महात्मनः प्रतिगृह्यामराभागान् प्रतिजग्मुर्यतागतं समाप्तदीक्षा नियमः पत्नीगणसमन्वितः प्रविवेश पुरीं राजा सभृत्यबलवाहनः यथार्हं पूजितास्तेन राज्ञा च पृथिवीश्वराः मुदिताः प्रययुर्देशान् प्रणम्य मुनिपुङ्गवम् श्रीमतां गच्छतां तेषां स्वगृहाणि पुराततः बलानि राज्ञाम् शुभ्राणि प्रहृष्टानि च काशिरे गतेषु पृथिवीशेषु राजा दशरथः पुनः प्रविवेशपुरीं श्रीमान् पुरस्कृत्य द्विजोत्तमान् शान्तया प्रययौ सार्धं ऋष्यशृङ्गस्सु पूजितः अनुगम्यमानो राज्ञा च सानुयात्रेण धीमता एवम् विसृज्य तान् सर्वान् राजा सम्पूर्णमाणसः उवास सुखितस्तत्र पुत्रोत्पत्तिम् विचिन्तयन् ततो यज्ञे समाप्ते तु ऋतूनां षट् समत्ययुः ततश्च द्वादशे मासे चैत्रे नावमिकेति नक्षत्रे दिति दैवत्ये स्वोचसंस्थेषु पञ्चसु ग्रहेषु कर्कटे लग्ने वाक्पतविन्दुना सह क्रोध्यमाने जगन्नाथं सर्वलोकनमस्कृतं कौसल्यजनय रामं दिव्यलक्षणसंयुतम् जनकीकान्तस्मरणं जय जय राम राम जानकीकान्तस्मरणं जय जय राम राम जानकीकान्तस्मरणं जय जय राम राम विष्णोरर्दं महाभागं पुत्रमैक्ष्वाकुनन्दनं लोहिताक्षं महाबाहुं रक्तों दुन्दुविस्वनम् कौसल्याशुशुबीतेन पुत्रेनामि तेजसा यतावरेण देवाना अदितेर्वज्रपाणिना भरतो नाम कैकेय्यां जज्ञे सत्यपराक्रमः साक्षाद्विष्णोश्चतुर्भागः सर्वैः समुदितो गुणैः अत लक्ष्मणशत्रुघ्नौ सुमित्रा जनयत्सुतौ वीरौ सर्वास्त्रकुशलौ विष्णोरर्दसमन्वितौ पुष्ये जातस्तु भरतो मीनलग्ने प्रसन्नदीः सार्पे जातौ तु सौमित्री कुलीरे व्युदिते रवौ राज्ञः पुत्र महात्मानश्चत्वारो जज्ञिरे पृथक् गुणवन्तोऽनुरूपाश रुच्या प्रोष्टपदोपमाः जगुः कलं गन्धर्वा ननुतुश्चाप्सरोगणाः देवदुन्दुभयो नेदुः पुष्पवृष्टिश्च कात्पतत् उत्सवश्च महानासीदयोध्यायां जनाकुलः रत्याश्च जनसंबादा नटनर्तकसङ्कुलाः गायनैश्च विराविन्यो वादनैश्च तथा परैः विरेजुर्विपुलास्तत्र सर्वरत्नसमन्विताः प्रदेयांश ददौ राजा सूतमागदवन्दिनां ब्राह्मणेभ्यो ददौ वि गोदनानि सहस्रशः अतिथ्यैकादशाहन्तु नाम कर्म तथाकरोत् ज्येष्ठम् रामम् महात्मानम् भरतम् कैकयीसुतम् सौमित्रीम् लक्ष्मणमिति शत्रुघ्नम् अपरं तथा वसिष्ठः परमप्रियो नामानि कुरुते तदा ब्राह्मणान् भोजयामास पौरजानपदानपि अददद्ब्राह्मणानाम् च रत्नौगममममलम्बहु तेषाम् जन्मक्रियादीनि सर्वकर्माण्यकारयत् तेषाम् केतुरिव ज्येष्ठो रामो रतिकरः पितुः बभूव भूयो सर्वे वेदविदशूराः सर्वे लोकहितेरताः सर्वे ज्ञानोपसम्पन्नाः सर्वे समुदिता गुणैः तेषामपि महातेजा रामः सत्यपराक्रमः इष्टः सर्वस्य लोकस्य शशाङ्क इव निर्मलः गजस्कन्धेष्व पृष्ठे च धनुर्वेदे च निरतः पिता शुश्रूषणी बाल्याभृति सुस्निग्धो लक्ष्मणो लक्ष्मीवर्धन राम से लोकराम से सर्वप्रियकरस्तस्य रामस्यापि शरीरतः लक्ष्मणो लक्ष्मीसंपन्नो बहिः प्राणयिवापरः न च तेन विना निद्राम् लभते पुरुषोत्तमः मृष्टमन्नमुपानीतमश्नातिनहितं विना यदा हि हयमारूढो मृगयां याति राघवः अतैनम् पृष्ठतो सदनुः परिपालयन् भरतस्यापि शत्रुघ्नो लक्ष्मणावरजो हि सह प्राणैः प्रियतरो नित्यम् तस्य चासीत् तथा प्रियः स चतुर्भिर्महाभागैः पुत्रैर्दशरथः प्रियैः बभूव परमप्रीतो देवैरिव पितामहः ते यदा ज्ञानसम्पन्नाः सर्वे समुदिता गुणैः श्रीमन्तः कीर्तिमन्तश्च सर्वज्ञा दीर्घदर्शिनः तेषामेवं प्रभावाणाम् सर्वेषां दीप्ततेजसां पिता दशरथो हृष्टो ब्रह्मालोकाधिपोयता ते चापि मनुजव्याघ्रा वैदिकाध्ययने रताः पितृशुश्रूषणरता धनुर्वेदे च निश्चिताः अथ राजा दशरथस्तेषां दारक्रियां प्रति चिन्तयामास धर्मात्मा सोपाध्यायः स बान्धवः तस्य चिन्तयमानस्य मन्त्रिमध्ये महात्मनः महातेजा विश्वामित्रो महामुनिः स राज्ञो दर्शनाकाङ्क्षी द्वाराध्यक्षानुवाचः शीघ्रमाख्यातमाम् प्राप्तम् कौशिकं गादिनः सुतम् तच्छ्रुत्वा वचनं तस्य राज्ञो वेश्मप्रदुद्रुवुः सम्भ्रान्तमनसः सर्वे तेन वाक्येन चोदिताः ते गत्वा राजभवनम् विश्वामित्रम् ऋषिं तदा प्राप्तमावेदयामासु नृपायेक्ष्वा कवि तदा तेषां तद्वचनं श्रुत्वा स पुरोदा समाहितः प्रत्युज्जगामसंहृष्टो ब्रह्माणमिव वासवः सद्दृष्ट्वा ज्वलितम् दीप्त्या तापसंशितव्रतम् प्रहृष्टवदनो राजा ततोऽर्ग्यम् उपहारयत् स राज्ञः प्रतिगुह्यार्गम् शास्त्रदृष्टेन कर्मणा कुशलम् चाव्ययम् चैव पर्यपृच्छन्नरादिपम् पुरे कोशे जनपदे बान्धवेषु सुहृत्सु च कुशलम् कौशिको राज्ञः पर्यपृच्छत् सुधार्मिकः अपि ते सन्नता सर्वे सामन्तरिपवोजिताः दैवं च मानुषं चैव कर्म ते साध्वनुष्ठितं च समागम्य कुशलं मुनिपुङ्गवः ऋषिंशतान्यतान्यायं महाभाग उवाचः ते सर्वे हृष्टमनसः तस्य राज्ञो निवेशनं विविशुः पूजितास्तेन निषेन्दुश्च यथार्हतः अतः कृष्टमणा राजा विश्वामित्रम् महामुनिम् उवाच परमोदारो हृष्टस्तमपि पूजयन् यतामृतस्य सम्प्राप्तिर्यता वर्षमणोदके यथा सदृशदारेषु पुत्रजन्मा प्रजस्य वै प्रणष्टस्य यथा लाभो यता हर्षो महोदयः तथैवागमनम् मन्ये स्वागतन्ते महामुने कञ्चते परमं कामं करोमि किमुहर्षितः पात्रभूतोऽसि मे ब्रह्मण् दिष्ट्या प्राप्तोऽसि मानद द्य मे जन्म जीवितञ्च सुजीवितं यस्माद्विप्रेन्द्रमद्राक्षम् सुप्रभाता निशा मम पूर्वं राजर्षिशब्देन तपसा द्योतितप्रभः ब्रह्मर्षित्वम् अनुप्राप्तः पूज्योऽसि बहुधा मया तदद्भुतमभूद्विप्र पवित्रम् परमम् मम शुभक्षेत्रगतश्चाकम् तव सन्दर्शनात् प्रभो ब्रूहि यत् प्रार्थितम् तुव्यम् कार्यमागमनम् प्रति इच्छाम्यनुगृहीतोऽकम् त्वदर्थम् परिवृद्धये कार्यस्य न विमर्शं च गन्तुमर्हसि सुव्रत कर्ता चाहमशेषेण दैवतं हि भवान् मम मम चायमनुप्राप्तो महान् द्विज तवागमनजः कृत्स्नो द्विज इति हृदयसुखं निशम्य वाक्यं श्रुतिसुखमात्मवता विनीतमुक्तम् प्रथितगुणयशा गुणैर्विशिष्टः परमऋषिः परमं जगामहर्षम् इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये बालकाण्डे श्रीरामादि नाम जानकी कान्तस्मरणम् जय जय राम राम आञ्जनेय स्वामिकी जय सद्गुरुनाथमहाराज की जय स्वस्ति प्रजाभ्यः परिपालयन्तां न्यायेन मार्गेण न महीं गोब्राह्मणेभ्यः शुभमस्तु नित्यं लोका समस्ता सुखिनो भवन्तु काले वर्षतु पर्जन्यः पृथ्वी शालिनी देशोऽयं क्षोभरखितो ब्राह्मणाः सन्तु निर्भयाः अपुत्राः पुत्रिणः सन्तु पुत्रिणः सन्तु पौत्रिणः अदना सदनाः सन्तु जीवन्तु शरदां शतं चरितं रघुनाथस्य शतकोटिप्रविस्तरम् एकैकमक्षरं एक प्रोक्तं महापातकनाशनं शृण्वन् रामायणं भक्त्या पादम् पदमेव वा सयाति ब्रह्मणस्थानम् ब्रह्मणा पूज्यते सदा रामाय रामभद्राय रामचन्द्राय वेदसे रघुनाथाय नाथाय सीतायाः पतये नमः यन्मङ्गलम् सहस्राक्षि सर्वदेव नमस्कृते वृत्रनाशे समभवत् तत्ते भवतु मङ्गलम् यन्मङ्गलम् सुपर्णस्य विनता कल्पयत्पुरा अमृतम् प्रार्थयानस्य तत्ते भवतु मङ्गलम् मङ्गलम् कोसलेन्द्राय महनीय चक्रवर्तितनूजाय सार्वभौमाय मङ्गलम् अमृतोत्पादने दैत्यान् ङतो वज्रधरस्य यत् अदितिर्मङ्गलम् प्रादात् ते भवतु मङ्गलम् त्रीन् विक्रमान् प्रक्रमतो विष्णो रमिततेजसः राम तत्ते भवतु मङ्गलम् ऋषयः सागराद्वीपा वेदालोकादिशश्च ते मङ्गलानि महाबाहो दिशन्तु तव सर्वदा कायिन वाचा मनसेन्द्रियैर्वा बुद्ध्यात्मना वा प्रकृते स्वभावात् करोमि यद्यत् सकलं परस्मै नारायणायेति समर्पयामि जानकी कांतस्मण जय जय राम राम आंजनेय स्वामी की जय सदगुरुनाथ महाराज की जय ஸ்லோகமா பார்த்த ஸ்ரீராம ஜனனத்தை கொஞ்சம் தமிழையும் தெரிந்து கொள்ளலாம் ரிஷ்யிருங்க புத்திர யாகம் பண்ணி முடித்து உடனே அந்த அக்னியில இருந்து தேஜோமயமாக வந்தார் அவர் கையில ஒரு தங்க பாத்திரம் வெள்ளி மூடி போட்ட ஒரு தங்க பாத்திரம் வைத்திருந்தார் அதை பார்த்த உடனே எல்லாரும் எழுந்து அவரை வணங்கினார்கள் தசரதரும் எழுந்து அவரை கை கூப்பி வணங்கி நீங்கள் யார் நான் உங்களுக்கு என்ன பண்ணனும் அப்படின்னு சொல்லி கேட்கிறார் வந்தவர் சொல்ற ராஜன் அர்ச்சயதா தேவான் அத்திய பிராப்தம்

மீதி இருந்த அரைக்காலை சுமித்ரைக்கு கொடுக்கிறார் அதை சந்தோஷமாக எடுத்துக்கொள்கிறார்கள் ரொம்ப ஆச்சரியமும் சந்தோஷமும் அடைஞ்ச தசரத மகாராஜா இப்படி தன்னோட வேள்விக்கு உடனே கை மேல பலன் கிடைச்சிருக்கேன் நமஸ்காரம் பண்றார் யாகத்துக்கு வந்தவா எல்லாரும் சந்தோஷப்பட்டு விடை பெற்றுக் கொள்கிறார்கள் எல்லா ராஜாக்களும் ரிஷிகளும் தஷரத் உத்தரவு வாங்கிட்டு அங்கே கிளம்புறா ரிஷியரும் தன்னுடைய மனைவி சாந்தாவோட எல்லாரும் அங்கிருந்து திரும்பி போறா அவளுடைய இடத்துக்கு தசரத மகாராஜவும் புத்திரோதை எதிர்பார்த்து காத்து அந்த யாகம் முடிஞ்சது பன்னிரெண்டாவது மாசம் புனர்வசு நட்சத்திரத்துல சாக்ஷாத் விஷ்ணு பகவான் கௌசல்யா தேவிக்கு புத்திரனாக ராமனாக அவதாரம் செய்தார் கைகேயி பரதனை பெற்றெடுத்தால் சுமித்ரி லக்ஷ்மண சத்ருகுணர் அப்படின்னு இரட்டை குழந்தைகளை பெற்றெடுத்தால் வானத்திலிருந்து தேவர்கள் எல்லாம் பூமாறி பொழிந்தனர் தேசத்துல எல்லாரும் ராஜாக்கு குழந்தை பிறந்திருக்குன்னு பயங்கர சந்தோஷத்துல கொண்டாடுறா ராஜாவும் பரம சந்தோஷ பட்டு எல்லோருக்கும் சாப்பாடு போட்டா அளவற்ற செல்வத்தை எல்லாம் தானங்கள் செய்தார் வசிஷ்டர் குழந்தைகளுக்கு கௌசல்யாவோட பிள்ளைக்கு ராமன் பேர் வைச்சார் எல்லோருக்கும் இவன் சந்தோஷத்தை கொடுக்க போறான் அப்படின்னு ராமகா அப்படின்னு எல்லோரும் இவனை பார்த்து ரமிக்க போகிறார்கள்னு ராமன் பேர் வைத்தார் பரதன் பக்தியோட இருப்பான் ராம பக்திக்கு பேர் போனவனாக விளங்க போறான்னு பரதன்னு பேர் வைத்தார் லக்ஷ்மணன் இவன் வந்து நிறைய கைங்கரிய லட்சுமி சம்பாதிக்க போகிறான்னு அவனுக்கு லக்ஷ்மணன் பேர் வைத்தார் இவன் பரதனுக்கு அடியவனாக அடியாருக்கு அடியனாக இருந்து சத்ருக்களையும் ஜெயிக்க போகிறான்னு பேர் வைக்கிறதுக்காகவே வசிஷ்டர் நாள் இந்த ராமர் அவதாரம் குலகுருவா காத்துக்கார் இந்த குழந்தைகளுக்கு பெயர் வைத்து பரம சந்தோஷம் அடைந்தார் எல்லோரும் சேர்ந்து உற்சவமெல்லாம் கொண்டாடினார்கள் எல்லோருக்கும் பரம சந்தோஷம் ராமர் ஜனனம் பரம மங்களமான ஒரு கட்டம் இதை கேட்கிறது ரொம்ப பாக்கியம் இதை இந்த தினத்துல சசிப்பவர்களுக்கும் கேட்பவர்களுக்கும் பரம மங்களம் உண்டாகும் என்பதில் அயமில்லை ஜானகி காந்த ஸ்மரணம் ஜெய் ஜெய் ராம ஆஞ்சநேய கி ஜெய் சத்குருநாத் மகராஜ் கி ஜெய்